सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ अष्टाविंशोऽध्यायः। श्रीभगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथं स्वधर्माचरणं शक्त्या विधर्माच्च निवर्तनं दैवात् लब्धेन सन्तोष आत्मविच्चरणार्चनं ग्राम्यधर्मनिवृत्तिश्च मोक्षधर्मरतिस्तथा मितमेध्यादनं शश्वते विविक्तक्षेमसेवनम् अहिंसा सत्यमस्तेयं यावदर्थपरिग्रहः ब्रह्मचर्यं तपःशौचं स्वाध्यायः पुरुषार्चनं मौनं सदासनजय स्थैर्यं प्राणजय शनैः प्रत्याहारश्चेन्द्रियाणां विषयान् मनसा हृदि स्वदेश्न्यानाम् एकदेशे मनसा प्राणधारणं वैकुण्ठलीलाभिध्यानं समादानं तथात्मनः एतैरन्यैश्च पतिभिः मनोदुष्टम् असत्पथं बुद्ध्या युञ्जीतशनकैः जितप्राणो हि यतन्त्रितः शुचौ देशे प्रतिष्ठाप्य विजितासनासनं तस्मिन् स्वस्ति समासीन ऋजुकायः समभ्यसेत् प्राणस्य शोधयेन्मार्गं पूरकुम्भकरेचकैः प्रतिकूलेन वाचित्तं यथा स्थिरमसञ्चलम् मनोचिरात् स्याद्विरजं जितश्वासस्य योगिनः वाय्वग्निभ्यां यथा लोहं ध्मातं त्यजति वैमलं प्राणायामैर्दहेद् दोषान् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेनान्यीश्वरान् गुणान् यदा मनस्वं विरजं योगेन सुसमाहितं काष्ठां भगवतो ध्यायेत् स्वनासाग्रावलोकनः प्रसन्नवदनाम्बोजं पद्मगर्भारुणीक्षणं नीलोत्पलदलश्यामं शङ्खचक्रगदाधरं लसत्पङ्कजकिञ्चल्क पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजते कौस्तुभामुक्तकन्धरं मत्तद्विरेपकलया परीतं वनमालया पराग्यहारवलय किरीटाङ्गदनूपुरं काञ्चीगुणोल्लसच्छ्रोणिं हृदयाम्बोजविष्टरं दर्शनीयतमं शान्तं मनोनयनवर्धनम् आपिच्य दर्शनं शश्वते सर्वलोकनमस्कृतं सन्तं वयसि कैशोरे वृद्ध्यानुग्रहकातरं कीर्तन्यतीर्थयशसं पुण्यश्लोकयशस्तरं ध्यायेद्धेवं समग्राङ्गं यावन्न च्यवति मनः स्थितं व्रजन्तमासीनं शयानं वा गुहाशयं प्रेक्षणीये हितं ध्यायेत् शुद्धभावेन चेतसा तस्मिन् लब्धपदं चित्तं सर्वावयवसंस्थितं विलक्ष्यैकत्र संयुज्याद् अङ्गे भगवतो मुनिः सञ्चिन्तयेद् भगवतश्चरणारविन्दं वज्राङ्कुशध्वजसरोरुहलाञ्जनाट्यम् उत्तुङ्गरक्तविलसन्नखचक्रवाल ज्योत्स्नाभिः आहतमहद्धृतयान्धकारम् यच्चौच निःसृतसरेत् प्रवरोदकेन तीर्थेन मूर्ध्न्याधिकृतेन शिव शिवोऽभूत् ध्यातुर्मनःशमल शैलनिसृष्टवज्रं ध्यायेत् चिरं भगवतश्चरणारविन्दम् जानोद्वयं जलजलोचनया जनन्या लक्ष्म्याखिलस्य सुरवन्दितया विधातुः ऊर्वोर्निधाय करपल्लवरोचिषायते
संलालितं हृदि विभोरभवस्य कुर्यात् ऊरु सुपर्णभुजयोरधिशोभमानौ ओजोनिधि अतसि काकुसुमावभासौ व्यालम्बि पीतावरवाससि वर्तमान काञ्चीकलापपरिरम्बिनितम्बबिम्बम् नाभिहृदं भुवनकोशगुहोधरस्थं यत्रात्मयोनिधिषणा किल लोकपद्मं व्यूढं हरिन्मणिवृषस्तनयोरमुष्य ध्यायेद्द्वयं विशदहारमयूकगौरं वक्षोदिवासं ऋषभस्य महाविभूतेः पुंसां मनोनयननिर्वृतिमादधानं कण्ठं च कौस्तुभमनोरधिभूषणार्थं कुर्यान्मनस्यखिललोकनमस्कृतस्य बाहूंश्च मन्दरगिरेः परिवर्तनेन निर्निक्तबाहुवलयान् अधिलोकपालान् सञ्चिन्तयेद्दशशतारमसह्यते जग शङ्खं च तत्करसरोरुहराजहंसं कौमोदकीं भगवतो दयितां स्मरेत दिग्धामरातिभटशोणितकर्दमेन मालां मधुव्रतवरूतगिरोपगुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कण्ठे भृत्यानुकम्पितधियेह गृहीतमूर्तेः सञ्चिन्तयेद् भगवतो वदनारविन्दं यद्विस्फुरन् मकरकुण्डलवल्गितेन विद्योतितामलकपोलमुदारणासं यच्छ्रीनिकेतमलिभिः परिसेव्यमानं भूत्या स्वया कुटिलकुन्तलवृन्दजुष्टं मीनद्वयाश्रयमधिक्षिपधब्जनेत्रं ध्यायेन्मनोमयमतन्द्रित उल्लसद्भ्रो तस्यावलोकमधिकं कृपयाति घोर तापत्रयोपशमनया निःस्पृष्टमक्ष्णोः स्निग्धस्मितानुगुणितं विपुलप्रसादं ध्यायेच्चिरं विपुलभावनया गुहायां हासं हरेरवनता किल लोकतीव्र शोकाश्रुसागरविशोषणमत्युदारं सम्मोहनाय रचितं निजमाययास्य भ्रूमण्डलं मुनिकृते मकरध्वजस्य ध्यानायनं प्रगसितं बहुलादरोष्ट भासारुणायिततनुद्विजकुन्दपङ्क्ति ध्यायेत् स्वदेहकुहरे वसितस्य विष्णोः भक्त्यार्त्रयार्पितमनान् पृथक् दिदृक्षेत् 21st ஸ்லோகம் to 33 ஸ்லோகம் வரைக்கும் பகவானுடைய பாதாதிகேஷ வர்ணனை. एवं हरो भगवती प्रतिलब्धभावो भक्त्या द्रवधृतय उत्पुलकः प्रमोदात् औत्कण्ठ्यबाष्पकलया मुहुरर्ध्यमानः तच्चापि चित्तबडिशं शनकैर्वियुङ्क्ते मुक्ताश्रयं यर्हि निर्विषयं विरक्तं निर्वाणमृच्छति मनः सहसा यथार्चिः आत्मानमत्र पुरुषो व्यवधानम् एकम् अन्वीक्षते प्रतिनिवृत्तगुणप्रवाहः सोऽप्येतया चरमया मनसो निवृत्त्या तस्मिन् महिम्यवसितः सुखदुःखबाह्ये हेतुत्वमप्यसति कर्तरि दुःखयोर्यत् स्वात्मन् विदत्त उपलब्धपरात्मकाष्ठः देहं च तं न चरमस्थितं उत्थितं वा सिद्धो विपश्यति यतोऽध्यगमत्स्वरूपं दैवादुपेतमत दैववशादपेतं वासो यथा परिकृतं मदिरामदान्धः देहोऽपि दैववशगः खलु कर्म यावत् स्वारम्भकं प्रति समीक्षत एव सासुः
तं सप्रपञ्चमधिरूढसमाधियोगः स्वाप्नं पुनर्न भजते प्रतिबुद्धवस्तुः यथा पुत्रा च वित्ता च पृतं मर्त्यः प्रतीयते अप्यात्मत्वेनाभिमताद् देहाद्धिः पुरुषस्तथा यतोल्मुखाद् विस्फुलिङ्गाद् धूमाद्वापि स्वसम्भवात् अप्यात्मत्वेनाभिमताद् यथाग्निः पृथगुल्मुखात् भूतेन्द्रियान्तःकरणात् प्रधानात् जीवसंहितात् आत्मा तथा पृथग्द्रष्टा भगवान् ब्रह्मसंहितः सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि ईक्षेतानन्यभावेन भूतेष्विव तदात्मतां स्वयोनिषु यथा ज्योतिः एकं नाना प्रतीयते योनीनां गुणवैषम्यात् तथात्मा प्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिं दैवीं सदसदात्मिकां दुर्विभाव्यां पराभाव्य स्वरूपेणावतिष्ठते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलेये साधनानुष्ठानं नाम 28 सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।